राम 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 सर्वेभ्यः। क्षम्यतां for 2 minute delay. We shall begin today's class. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्. Okay, we shall begin with the revision of yesterday's shlokas. Sayankit, first 3 shlokas. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजाननम् दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयन्निवसतु वदने सर्वदा सुप्रसन्ना. Aditi, continue. कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्. वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिम्. यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्. गोष्पदीकृतवाराशिं मशकीकृतराक्षसम् रामायणमहामाला रत्नौ वन्दे नीलात्मजम्. Okay. Sayankit. Anjananandanam अञ्जनानन्दनम् अञ्जनानन्दनम् Veeram वीरं वीरं Janaki जानकी जानकी Shokanashanam शोकनाशनं शोकनाशनं Kapisham कपीशं कपीशं Akshahantaram अक्षहन्तारं अक्षहन्तारं Vande वन्दे वन्दे Lankabhayankaram लङ्काभयङ्करं लङ्काभयङ्करम् Anjananandanam Veeram
अञ्जनानन्दनं वीरम् अञ्जनानन्दनं वीरम् जानकी शोकनाशनम् जानकी शोकनाशनं जानकी शोकनाशनम् कपीशमक्षहन्तारम् कपीशमक्षहन्तारं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करम् Now for the full line. Anjananandanau Veeram Janaki Shokanashanam Kapishamakshahantaram Vande Lankabhayankaram. Sorry. Anjananandanau Veeram Janaki Shokanashanam अञ्जनानन्दनं वीरं जानकी शोकनाशनम् अञ्जनानन्दनं वीरं जानकी शोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् Full shloka twice. अञ्जनानन्दनवीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्. Okay, just in the first pada, when you say Anjananandanau, I should hear a nasal, sort of nasal sound. Anjananandanau Veeram it is. Okay? Could you repeat only that pada? अञ्जनानन्दनं वीरम्. Okay. Aditi? उल्लङ्घ्य सिन्धोः उल्लङ्घ्य सिन्धोः उल्लङ्घ्य सिन्धोः सलिलं सलीलं सलिलं सलीलं सलिलं सलीलं यशोकवह्निं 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 जनकात्मजायाः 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 आदाय तेनैव आदाय तेनैव आदाय तेनैव ददाह लङ्काम् ददाह लङ्काम् ददाह लङ्काम् नमामि तम् नमामि तम् नमामि तम् प्राञ्जलिराञ्जनेयम् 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 उल्लङ्घ्य सिन्धोः सलिलं सलीलम् उल्लङ्घ्य सिन्धोः सलिलं सलीलम् उल्लङ्घ्य सिन्धोः सलिलं सलीलम्
यशोकवह्निं जनकात्मजायाः यशोकवह्निं जनकात्मजायाः यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् आदाय तेनैव ददाह लङ्काम् आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् नमामि तं प्राञ्जलिराञ्जनेयम् नमामि तं प्राञ्जलिराञ्जनेयम् उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निं जनकात्मजायाः उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निं जनकात्मजायाः उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् Full shloka twice. उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् Did you say Lanka or Lankam? लङ्काम् Okay. Sainkit? आञ्जनेयम् आञ्जनेयम् अतिपाटलाननम् काञ्चनाद्रि कमनीयविग्रहम् पारिजात तरुमूलवासिनम् भावयामि पवमाननन्दनम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनम्
पारिजाततरुमूलवासिनं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् भावयामि पवमाननन्दनं भावयामि पवमाननन्दनम् Now I'll tell two lines together. Two. आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् The whole shloka twice. आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् Good. Aditi? यत्र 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 रघुनाथकीर्तनम् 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 तत्र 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 कृतमस्तकाञ्जलिम् कृतमस्तकाञ्जलिम् बाष्पवारी परिपूर्णलोचनम् मारुतिन्नमत राक्षसान्तकम् यत्र यत्र रघुनाथकीर्तनम् यत्र यत्र रघुनाथकीर्तनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् तत्र तत्र कृतमस्तकाञ्जलिम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् बाष्पवारि परिपूर्णलोचनम् बाष्पवारि परिपूर्णलोचनम् मारुतिन्नमत राक्षसान्तकम् मारुतिन्नमत राक्षसान्तकम् मारुतिन्नमत राक्षसान्तकम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र
यत्र कृतमस्तकाञ्जलिम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् Fully once, twice. यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् Next, Sankit. So we have in our Dhyana shlokas the hero of the whole Ramayana is Hanuman. So we have a lot of shlokas generally chanted in praise of Hanuman. Manojavam मनोजवम् Marutatulyavegam मारुततुल्यवेगम् Jitendriyam जितेन्द्रियम् Buddhimatam Varishtham बुद्धिमतां वरिष्ठम् Vatatmajam वातात्मजम् Vanarayuthamukyam वानरयूथमुख्यम् Sriramadutam श्रीरामदूतम् Shirasa namami शिरसा नमामि Manojavam Marutatulyavegam मनोजवं मारुततुल्यवेगम् Jitendriyam Buddhimatam Varishtham जितेन्द्रियं बुद्धिमतां वरिष्ठम् Okay, do not complicate that. It is just buddhimatam. Just make your mouth in a round manner. That's it. Vatatmajam vanarayuthamukyam वातात्मजं वानरयूथमुख्यम् Sriramadutam Shirasa namami श्रीरामदूतं शिरसा नमामि Manojavam Marutatulyavegam Jitendriyam Buddhimatam Varishtham मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम्
वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि Full shloka twice. मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि Aditi? Sorry. यः कर्णाञ्जलि यः कर्णाञ्जलि सम्पुटैरहरहः Can you repeat? सम्पुटैरहरहः सम्पुटैरहरहः सम्यक् पिबत्यादरात् पिबत्यादरात् वाल्मीकेः वदनारविन्दगलितं रामायणाख्यम् रामायणाख्यं मधु जन्मव्याधि जराविपत्तिमरणैः जराविपत्तिमरणैः अत्यन्तसोपद्रवम् संसारं सविहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं
दगलितं रामायणाख्यं मधु रामायणाख्यं मधु रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैः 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 अत्यन्तसोपद्रवम् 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 संसारं स विहाय गच्छति पुमान् संसारं स विहाय गच्छति पुमान् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् विष्णोः पदं शाश्वतम् विष्णोः पदं शाश्वतम् यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवम् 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 संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् When you say the sha, the mudhanya sha, let it be sha, Vishnov padam. The Shanmukha sha, Vishnov padam shashvatam. Let it not sound like Shankara sha. Tell that line again. संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् Okay. This shloka I shall tell once and you can repeat once more. Then you can read the whole shloka. यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम्
विपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् Whole shloka यः twice. यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितम् रामायणाख्यं मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितम् रामायणाख्यं मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् Good. Okay. The last shloka for today, Sankit. Tadupagata तदुपगत समाससन्धियोगम् समाससन्धियोगम् सममधुरोपनतार्थ सममधुरोपनतार्थ वाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च वधन्निशामयध्वम् तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतम् दशशिरसश्च वधन्निशामयध्वम् तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतम्
दशशिरसश्च वधन्निशामयध्वम् रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम् रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम् fully twice. तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम् तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम् Okay. We shall revise today's shlokas once before going to the participants. Aditi, first 4 shlokas. Then Sayankit, the next 3 shlokas. Start. अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्ष can you repeat? कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्. The last line till the Parasavarna Marutin Namata. मारुतिं नमत राक्षसान्तकम्. Sayankit. मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि. Namami. Do not pull that, okay? Next. That's a hrasva. यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम्. Very good. तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम्. Good.
So we shall end our learning here today, learning of the new shlokas. We shall begin with the participants can recite yesterday's shlokas. Those of you who want to recite in yesterday's shlokas may raise your hands. 1 to 7. I shall skip the first shloka. Since most of us might know this, I shall skip the first shloka. We shall begin from the second shloka. Those of you who would like to chant, please raise your hands. Umavi, वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्. Okay, both the lines were right. Just try to keep it constant. If you're joining the two padas, fine. Vagishadya Sumanasas Sarvarthanam, you told in the first line. Second line, here you can't join, but in general, I'm telling. Second line, if you're joining, both the lines you join. And Yennatva, the Parasavarna, if you can remember and pronounce. Yennatva Kritakrityasyuhu Tannamami. Okay, thank you. Sorry. Shiny. Ram ji. Ram. Second one, Dorbhiyukta. Yes. Dorbhiyukta Chaturbhispatika-mani-nibha. Sorry. Slowly. Dorbhiyukta Chaturbhispatika-mani-mayi-makshamalam dadhana. Hastenaiken patmam pitamapi. Chashukam pustakam chaparena. भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना. Correct. Could you repeat only the first line, first part? Yes, but I don't know where to split it into two. No, you need not split it into two. It's not Dorbhiyukta, Dorbhiryukta. There's an ir there. That's it. Dorbhiryukta. If you want, stop after Dorbhiryukta and then continue Chaturbhispatika Manimayim. Okay. Dorbhiryukta Chaturbhispatika Manimayi Makshamalam Dadhana. Yes, okay. Kundendu Shankha. Could you tell that whole phrase? Kundendu Shankha Spatika. Bhasa Kundendu Shankha Spatika Maninibha Bhasamana Samana. Okay, just a small correction. When there are two Mahapranas next to each other, almost both have to be pronounced. Shankha Spatika. Ha is also Mahaprana. Oh, okay. That's so Bhasa Kundendu Shankha Spatika. Like that I should be saying. Yes. Okay, thank you. Ram. Vinay Shankar. Ram. Bhagini. Pujantam Ram Rameti Madhuram Madhuraksharam Aruhya Kavita Shakhaum Vande Valmiki Kokilam. Yes, sir. Sir, just a small session. It's not Valmiki, it's Valmiki. It's a half letter there. Valmiki. That's Valmiki Kokilam. Right. Okay, thank you. Thank you. Hari Iyer. Hari Iyer. Ram. वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः
शृण्वन् रामकथानादम् को न याति परां गतिम् Good. राम Prachi Kulkarni. Ram Ram. राम राम यः पिबन सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषमम् Could you tell the first line, first part? If यः पिबन सततं okay, that's when it's a half letter. रामचरितामृतसागरम् Just a minute. When it's a half letter, there is a line, right? Can you follow Yeah. Devanagari? Yes, I can. Yeah. So when it's a half letter, it's not pibana. I think that's generally in sometimes if our language is Hindi, we tend to tell that it's piban satatam. Okay. That's it. Shall I read it again then? Yes. And even in the last one, it's prachetasam akal. Like for the previous participant I just told, it's Valmiki, not Valmiki. So in the same way, it's piban satatam and it is prachetasam akalmasham, not akalamasham. Okay. Could you I'll repeat? try again. Yes. Yes. यः पिबन सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्. The last one was right. Only the first line try to correct. Piban satatam. Pibana, you're stopping it as pibana. Don't stop Okay. it there. पिबन् सततं. यः Yes. पिबन् सततं. Yes, you're right. Shall I Rita Uday. No, again? Okay. Yes. tomorrow. Yeah. Rita Uday Kumar. Namaste Bhagini. Sixth sloka. Seventh one. You want to read the sixth one? Goshpadi Krita. No, I will do the seventh one. Goshpadi Krita Varamshim Mashaki Krita Rakshasam Ramayana Mahamalatnam Vande Nilatmajam. Okay. Dhruva Charan Singh. You can read this. Ram Bhagini. Ram. This 6 words, ma'am? 6? Yes, sixth Sixth one. one? Yes. Okay, thank you, ma'am. Yeah, piban satatam ramacharitamritasagaram atriptastam munim vande pracetasamalmasam. Okay. Yeah. Deepa Mahadevan, fifth one. Thank you, ma'am. Ram. Ram. Deepa Mahadevan. Ha. Ram. वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादम् को न याति पराङ्गतिम्. Okay. Here it's not Shrunvan, it's Shrinvan. Shrinvan. Yes. Shrikara. Because when you say Shru, it's when you have a U ki matra, you say Shru. So there's a difference between Shri, Shru, and Shra. So here it is Shri. Yeah, sure. I'll change. Thank you. Otherwise, Ritu Bahuguna. Valmiki. One minute, the previous shloka. Just a second. Fourth one. Pujantam Ram Rameti Maduram Maduraksharam Arubhya Kavita Shakham Vande Valmiki Kokilam. You chanted well. Just try to pronounce the Mahapranas. Madhuram, Madhuraksharam. The Mahapranas, try to stress on them. That's it.
Madhuram Madhuraksasam. Raksharam. Sorry, Raksharam. Yes. Right. It's just as we read and revise over the classes, by the time we finish the course, we will get the fluency, and most of you would have by heart also, so no issues. It's just by learning. Those of you who have chanted, please put your hands down so that it's easier for me. Vasumati Ramachandra. नमस्ते Namaste. दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयी मक्षमालान्दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना. Well chanted. Like I told one of the participants when they chanted the same shloka, and there are two Mahapranas almost next to each other, we have to pronounce both. Shankhas Phatika in the first line, Chaturbhis Phatika. So both of that, I think you missed it. Please make sure you pronounce them. That's it. पुनः वदामि वा? Only that place you can repeat. Dorbhiryukta. युक्ता चतुर्भिः स्फटिकमणिमयी मक्षमा Okay, Bhasa Kundendu. भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा स्फटिकमणिनिभा. Yes, just take care of that. ओके, धन्यवादः. तदेव अस्तु, धन्यवादः. Sriram Sridharan, second one. The second one. वागीतार्यास्तु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननम्. Okay, well done. Okay, we've completed. Sorry. So we've completed the revision 2 times. Those of you whom I've left out, definitely I shall ask tomorrow when we revise the next set of shlokas. So before ending the class, if any of you, I saw a few questions regarding the script in regional language, I shall confirm soon after asking. And PDF also, I think it will be in the course page. If not, I shall definitely get back regarding that also. Other than the materials, if you have any other doubt, please raise your hand. If you have doubts, other than the materials for the class, which I shall be telling soon. Please put your hands down if you've raised it for chanting. If you have doubt, please raise your hands. Sarita, you have a doubt? Okay. Pradipta Nath, you have a doubt? Yes, ma'am. Am I audible? Yes. Ma'am, about the assignment, about the exam, how we can finish? Okay, about the assessment, we've given it in the course page. Please do check once in the course page. We've given approximate dates and the portions, everything. Please do check that once. If not, please get back to us. Okay. It's given in the course page itself. Okay. Assessments and what are the portions regarding that. Kantapata, Parayana, for both, we've given specifics. Please check out the course page. Okay. Thank you. Okay.
ओके, धन्यवादाः सर्वेभ्यः।